पश्येमार्षविजत्राः स्थिरैरङ्ग्रै दृष्टुवागुं सस्तनो विद्यसे महि देवहितं यदायुः पिन्नु सरदो यन्ति देवा यत्रान् चक्राझरशन्दनो नाम्मा पुत्राश्यो यदवितरो भवन्ति मानो मध्यारिकिता युगन्तो यदिद्यो यदितिरन्तरिक्षमदिति ताशपिताशबुधः विश्वे देवा यदितिः पञ्चजनां यदितिर्जातमदितरित्वं माद्योः शान्तिरन्तरिक्षगुं शान्तिः विशान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्ति शान्तिरेव शान्तिः श्यामा शान्तिरेधिर्यतो यतः समीहसे ततो नो अवयं गुरु नः गुरुप्रजाभ्यो हयन्यः पशुभ्यः सुशान् मन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सची पुरंदराभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो देवीभ्यो नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः विशेषं माधवं दण्डे दण्डपाणि च भैरवं वन्दे काशी गुहा गंगा भवामी मरकर्णिका वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरो भानो ब्रह्म विष्णु महेश्वर सरस्वती प्रणम्यादौ धर्मकामाश्च सिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः।